ओम शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। निधाय हृदि विश्वेशं विधाय गुरुवन्दनं बालानां सुखबोधाय क्रियते तर्कसङ्ग्रहः अखिलागमसञ्चार श्रीकृष्णाख्यं परं महः ध्यात्वा गोवर्धनसुधीस्तनुते न्यायबोधिनीम्। एतावत्पर्यन्तं समवायि असमवायि निमित्तकारणानां लक्षणं जातं। तदुत्तरं तदेतत् त्रिविधकारणमध्ये यदसाधारणं कारणं तदेव करणम् इति करणस्य लक्षणम् इदानीम् उपपाद्यते। तदेतदिति यदसाधारणकारणमिति व्यापारवत्वे सति इति पूरणीयम्। तथा च केवलम् असाधारणकारणं यत् नाम त्रिविधकारणमध्ये समवायि असमवायि निमित्तकारणेषु मध्ये नाम तेषां मध्ये यद् असाधारणकारणम् इत्युक्तौ तावन्मात्रं न अत्र सम्भवति। नाम केवलम् असाधारणकारणं यत् तदेव करणमिति वक्तुं नैव शक्यते, किन्तु तत्र व्यापारवत्वम् इत्यपि तत्र पूरणीयं, नाम तदपि योजनीयं। तथा च व्यापारवत्वे सति असाधारणकारणत्वं करणत्वम् इति भवति। तथा च व्यापारवत्वे सति इति पूरणीयम्। अन्यथा कपालतन्तुसंयोगयोरतिव्याप्तिः। किमर्थं? कपालतन्तुसंयोगयोरपि कार्यत्वातिरिक्त घटत्वपटत्वावच्छिन्नं प्रति कारणत्वात् इति। नाम असाधारणकारणत्वम् अस्ति एव इति। नाम कपालतन्तुसंयोगयोः इत्यस्य कपालसंयोगे तन्तुसंयोगे च इत्याशयः। अतः कपालतन्तु नाम कपालसंयोगस्य तन्तुद्वयसंयोगस्यापि असाधारणकारणत्वमस्ति। किमर्थं? कपालद्वयसंयोगः किं प्रति कारणं? घटं प्रत्येव कारणं। कार्यं प्रति इति कार्यसामान्यं प्रति कारणमिति नास्ति। तथा च कार्यत्वातिरिक्त घटत्वावच्छिन्न कार्यता निरूपित कारणता, कार्यत्वातिरिक्त पटत्वावच्छिन्न कार्यता निरूपित कारणता इति एतादृश कारणकारणत्वम् अस्त्येव। तत्र अतिव्याप्तिः स्यात्। अतः किं निवेश्यते? व्यापारवत्वं नाम व्यापारविशिष्टत्वम् इति तत्र दलं निवेश्यते। तथा सति व्यापारवत्वे सति इति करणलक्षणे विशेषणं देयमेव। तर्हि इदानीं व्यापारवत्वम् इत्यागतं। व्यापारवत्वं नाम व्यापारविशिष्टत्वम् इत्युक्तं। तर्हि आदौ व्यापारविशिष्टत्वम् इति ज्ञानं कदा सम्भवति? व्यापारः नाम कः इति यदा ज्ञायते तदानीमेव व्यापारविशिष्टः इत्यर्थः अस्माभिः ज्ञातुं शक्यते। अतः आदौ व्यापारः नाम कः इत्युच्यते। इदमपि प्रायः पूर्वं कदाचित् उक्तमिति मन्ये। व्यापारः नाम कः, व्यापारत्वं च कीदृशमिति। तथापि पुनः भवतु अत्र आगतमिति यतः पुनः पठामः। तज्जन्यत्वे सति तज्जन्यजनकत्वम् इति। तज्जन्यत्वे सति तज्जन्यजनकत्वं व्यापारत्वं नाम व्यापारः नाम कः? तज्जन्यः तज्जन्यजनकश्च यः भवति सः भवति व्यापारः। तथा च भवति हि दण्डजन्यत्वे सति दण्डजन्यता भ्रमणात्मकव्यापारस्य। इदानीं भ्रमणम् अस्ति। कस्य भ्रमणं? चक्रस्य भ्रमणम् अत्र अभिप्रेतं। चक्रस्य भ्रमणं केन जायते? तत्र दण्डेन खलु चक्रस्य भ्रमणं जायते। अतः दण्डजन्यत्वं चक्रभ्रमणे अस्ति। एवमेव दण्डेन घटोऽपि जायते। अतः दण्डजन्य घटजनकत्वं घटजनकत्वमपि भ्रमणात्मकव्यापारे अस्ति इत्यतः भ्रमणात्मकव्यापारः भ्रमणं व्यापारः भवति। नाम साधारणतया व्यापारशब्दः क्रिया इत्यस्मिन् अर्थे प्रयुज्यते, किन्तु प्रकृते व्यापारशब्दः पारिभाषिकः। अत्र विद्यमानः व्यापारशब्दः पारिभाषिकः। अतः तत्र इदम् अस्ति वा न वा इति द्रष्टव्यं। तज्जन्यत्वे सति तज्जन्यजनकत्वम्। अतः भ्रमणात्मकव्यापारः अस्ति। भ्रमणे व्यापारत्वम् अस्ति। तादृशव्यापारविशिष्टः कः भवति? दण्डः भवति। इत्यतः व्यापारवत्वे सति असाधारणकारणत्वं दण्डे आगतम् इत्यतः दण्डः करणं भवति इति वक्तुं शक्यते। एवमेव
कपालद्वय एवं कपाल संयोग तंतु संयोगादेरपि किमस्ति व्यापारत्वम् अस्ति व्यापारवत्वं नास्ति व्यापारत्वमेव अस्ति तथा च तद् देरपि कपाल तंत्वादि व्यापारत्वं कपाल तंत्वादि जन्यत्वे सति कपाल तंत्वादि जन्य घटपटादि जनकत्वात् किमपि नास्ति। इदानीं पूर्वं किमुक्तं केवलम् असाधारण कारणं करणमित्युच्यते चेत् कपाल तंतु संयोगयोः करणलक्षणस्य अतिव्याप्तिरित्युक्तम्। इदानीं तत्र व्यापारवत्वे सति इति विशेषणेन तत्र अतिव्याप्तिर्वार्यते। कथम्? इदानीं कपालद्वय संयोगः कुत्र अस्ति? कपाले अस्ति। केन च उत्पद्यते? कपालेन उत्पद्यते। अतः कपालजन्यत्वं कपालद्वय संयोगे अस्ति। एवमेव कपालेन घटोऽपि जायते। कपालः समवायिकारणं घटं प्रति इत्युक्तम्। अतः कपालजन्य घटजनकत्वमपि कपालद्वय संयोगे अस्ति। एवमेव तन्तुद्वय संयोगेऽपि तन्तुजन्यत्वं तन्तुजन्यपटजनकत्वम् इति द्वयमप्यस्ति इत्यतः कपाल संयोगस्य नाम कपालद्वय संयोगस्य वा भवतु तन्तुद्वय संयोगस्य वा भवतु व्यापारत्वं सिद्धम्। अतः व्यापारत्वमेव अस्ति तत्र, न तु व्यापारवत्वं। व्यापारत्वं व्यापारवत्वम् अनयोः भेदः अस्ति खलु। वह्नित्वं वह्निमत्वम् अनयोः यथा वा भेदः तद्वदेव व्यापारत्वं व्यापारवत्वम् अनयोः अपि भेदः अस्ति। अतः कपालद्वय संयोगे अथवा तन्तुद्वय संयोगे वा व्यापारत्वमेव अस्ति, न तु व्यापारवत्वम् इत्यतः तत्र करणलक्षणस्य नातिव्याप्तिः। घटकरणम् इति इदानीं किमिति वक्तुं शक्यते? कपालः वा भवेत् दण्डः वा भवेत्, न तु भ्रमणम् अथवा कपालद्वय संयोगः। अवगतः? करणलक्षणे असाधारणत्वानुपादाने ईश्वरादृष्टादेरपि व्यापारवत्वात् करणत्वं स्यात् तस्तत्रातिव्याप्तिवारणाय असाधारण इति। पुनः इदानीं व्यापारवत्वमिति किमर्थं निवेशनीयम् इत्युक्तम्। असाधारणकारणं करणमिति किमर्थं वक्तव्यम् इति चेत् यदि तथा न निवेश्यते तदा सति करणलक्षणं किं भवति? व्यापारवत्वे सति कारणत्वं करणत्वम् इति सिद्ध्यति। तथा सति व्यापारवत्वे सति कारणत्वं कुत्र अस्ति? साधारणकारणे ईश्वरादृष्टादेष्वपि तत्र कारणत्वमस्ति। साधारणकारणानि खलु। तत्र व्यापारवत्वं कथञ्चिदपि वा भवतु उपपादयितुं शक्यते। किमर्थं? यः कोऽपि वा व्यापारः भवतु स सर्वोऽपि कार्यरूपः एव। व्यापारः नाम किम्? इदानीं कपालद्वय संयोगो वा भवतु भ्रमणं वा भवतु तत् कार्यमेव भवति। अतः कार्यसामान्यं प्रति ईश्वरस्य कारणत्वम् अस्ति वा न वा? ईश्वर अदृष्ट कालदिशां चतुर्णां कारणत्वम् अस्ति इति पूर्वमेव उक्तं। तर्हि तत्र तज्जन्यत्वे सति तज्जन्य जनकत्वरूप व्यापारत्वं कपालद्वय संयोगे वा भ्रमणे वा सम्भवत्येव। तद् विशिष्टत्वम् ईश्वरादृष्टादीनां सम्भवति इत्यतः व्यापारवत्वे सति कारणत्वं नाम साधारणकारणत्वं नाम कार्यत्वावच्छिन्न कार्यतानिरूपितकारणत्वम् इदमस्ति इति कृत्वा तत्र अतिव्याप्ति स्यात्। अतः असाधारणकारणत्वम् इति निवेशनीयं, न तु केवलं कारणत्वम् इति उच्यते। करणलक्षणे असाधारणत्वानुपादाने ईश्वरादृष्टादेरपि व्यापारवत्वात् करणत्वं स्यात् तस्तत्रातिव्याप्तिवारणाय असाधारणेति। इदानीम् एतावत्पर्यन्तं करणलक्षणं जातं। तदुत्तरं किमस्ति? तत्र प्रत्यक्षज्ञानकरणं प्रत्यक्षम्। इदानीं पूर्वं प्रमा चतुर्विधा प्रमाकरणं चतुर्विधम् इति पूर्वं निरूपितम्। इदानीं प्रत्यक्षं प्रथमप्राप्तं प्रमा प्राप्ता प्रमा भवति। अतः प्रत्यक्षानुमित्युपमिति शाब्दभेदात् इति पूर्वमागतम्। अतः प्रत्यक्षम् इति इन्द्रियेण जायमानं ज्ञानं प्रत्यक्षम् इत्युच्यते। इदानीं तस्य लक्षणमत्र उच्यते। षड्विध इन्द्रियभूत प्रत्यक्ष प्रमाण लक्षणमाह तत्रेति। तत्र प्रत्यक्ष ज्ञान कारणं प्रत्यक्षं, क्षम्यतां, प्रमाणस्यैव लक्षणम् उच्यते, न तु प्रमायाः। तथा च प्रत्यक्षं यद् ज्ञानं तादृश ज्ञानं प्रति यत् कारणम् अथवा करणं, प्रत्यक्ष ज्ञानं प्रति यत् करणं तत् प्रत्यक्ष प्रमाणम्। इदानीं प्रमाणस्य लक्षणम् उच्यते, प्रथम प्रमाणस्य लक्षणम् उच्यते प्रत्यक्ष ज्ञान करणम्। इदानीं करणं नाम अस्माभिर्ज्ञातं व्यापारवत्वे सति कारणत्वम् इति, अतः असाधारण कारणत्वम् इति। तथा च
प्रत्यक्षज्ञानं प्रति व्यापारवत्वे सति असाधारणकारणं यत् तत् प्रत्यक्षं नाम इन्द्रियम् इत्यर्थः। प्रमाभूत प्रत्यक्षादिषु प्रत्यक्षात्मकं यज्ञानं चाक्षुषादि प्रत्यक्षं तत्प्रति कारणं व्यापारवद असाधारण कारणम् इंद्रियं भवति इत्यतः प्रत्यक्ष ज्ञान कारणत्वं प्रत्यक्षस्य लक्षणम् इति। किमपि नास्ति। प्रमाभूत प्रत्यक्षादिषु प्रमा चतुर्विधा प्रत्यक्ष अनुमिति उपमिति शाब्द भेदात् प्रमा चतुर्विधा। तत्र यत् प्रमाभूति नाम प्रमायाम् अंतर चतुर्विध प्रमासु प्रथमा या प्रमा सा प्रत्यक्ष रूपा तथा च प्रत्यक्षात्मकं यज्ञानं नाम मूलोक्त मूलवाक्यस्यैव विवरणं दीयते प्रत्यक्ष ज्ञानकरणम् इत्यत्र। प्रत्यक्षात्मकं यज्ञानं चाक्षुषादि प्रत्यक्षं कतिविधं प्रत्यक्षं संभवति इत्युक्तौ षड्विधं प्रत्यक्षं संभवति। किमर्थं? षड् इन्द्रियाणि चक्षुस्त्वं मनांसि किं तत् चक्षुः त्वक् जिह्वा घ्राणं श्रोत्रं मनः इति षड् इन्द्रियाणि सन्ति इत्यतः षड्विधं प्रत्यक्षं चाक्षुषं स्पर्शनं रासनं घ्राणं श्रोत्रं श्रावणं मानसम् इति षड्विधं प्रत्यक्षं भवति। अतः षड्विध प्रत्यक्षं प्रत्यपि यत् कारणं कारणं नाम किं? व्यापारवत्तवे सति असाधारण कारणं तत् इन्द्रियं भवति तदेव इन्द्रियस्य लक्षणम्। इदानीं प्रत्यक्ष प्रमाणं तदेव भवति इन्द्रियमेव भवति। आद्य सन्निकर्षातिरिक्त चतुर्विध सन्निकर्षाणां समवाय रूपत्वेन व्यापारत्वं न संभवतीति इंद्रिय मनस्संयोगस्यैव बाह्य प्रत्यक्षे जननीये इंद्रिय व्यापारता बोध्या। इदानीम् अत्र कश्चन विषयः अयम्। इदानीं व्यापारवत्वे सति असाधारण कारणत्वं खलु करणत्वं नाम तर्हि प्रत्यक्षज्ञानस्य उत्पत्तौ इंद्रियस्य व्यापारवत्वे सति असाधारण कारणत्वम् अस्ति इति खलु वक्तव्यं। तर्हि इन्द्रियस्य कीदृश व्यापारवत्वम् अस्ति नाम तत्र कः व्यापारः? इन्द्रियस्य इन्द्रियेण प्रत्यक्षज्ञाने जननीये कः तत्र व्यापारः भवितुमर्हति इति आशंका। तर्हि तत्र अग्रे उच्यते षड्विध सन्निकर्षाः सन्ति खलु। कथं प्रत्यक्ष इन्द्रियेण ज्ञानम् उत्पद्यते इत्युक्तौ संयोगः संयुक्त समवायः संयुक्त समवेत समवायः समवायः समवेत समवायः विशेषण विशेष्य भावश्चेति इति षड्विध सन्निकर्षाः उच्यन्ते। नाम एतेषां विवरणं तु अग्रे भविष्यति। अतः षड्विध सन्निकर्षाः सन्ति खलु। एते सन्निकर्षाः सर्वेपि इन्द्रियेणेव खलु जायन्ते। अतः तत्र सन्निकर्षः एव व्यापारः भवतु तादृश व्यापार विशिष्टत्वम् इन्द्रियस्य भवतु इति तथैव व्यापारः सम्भवति वा इति चेत् तन्न सम्भवति। किमर्थम्? अत्र पश्यन्तु षड्विध सन्निकर्षेषु प्रथमः कः? संयोगः। संयोगः उत्पद्यते। किमर्थं? व्यापारः नाम किं? तज्जन्यत्वे सति तज्जन्यजनकः भवेत्। नाम तत्र जन्यत्वम् अपेक्षते। नाम उत्पत्ति उत्पादनशीलत्वं नाम उत्पत्तिमत्वं नाम यदुत्पद्यते स एव व्यापारः भवितुमर्हति। संयोगः उत्पद्यते इति उपपादयितुं शक्यते। किन्तु समवायः संयुक्त समवेत समवायः समवायः समवेत सम इति अन्यत् सर्वमपि कथमस्ति? समवायान्त सन्निकर्षाः अन्ये सर्वेपि। तर्हि समवायः कः अस्ति? नित्यसम्बन्धः समवायः इति खलु उच्यते। तर्हि समवायः नित्यः नाम न उत्पद्यते इति खलु। अतः समवायान्तानां सन्निकर्षाणाम् उत्पत्तिमत्वं नास्ति। अतः जन्यत्वं नास्ति इत्यतः तत्र जन्यत्वघटितं व्यापारत्वं न संभवति। अतः तत्र जन्यत्वघटितं व्यापारत्वं न संभवति। तर्हि तत्र कथं तर्हि कः तत्र व्यापारः भवितुमर्हति इति चेत् तत्र एका प्रक्रिया अस्ति। आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन इति। आत्मा मनसा संयुज्यते मन इन्द्रियेण इन्द्रियमर्थेन ततः प्रत्यक्षम् इति। प्रत्यक्षं यदा उत्पद्यते अस्माकं तत्र काचित् प्रक्रिया अस्ति। आदौ आत्ममनस्संयोगः तदुत्तरम् इन्द्रियमनस्संयोगः तदुत्तरं विषय इन्द्रियसंयोगः तदुत्तरमेव प्रत्यक्षम्। इदानीं घटप्रत्यक्षं नाम चक्षुरिन्द्रियेण घटस्य चाक्षुष प्रत्यक्षं जायते इत्युच्यते चेत् ततः प्राक् किमपेक्षते? प्रथमं
आत्ममनसोः संयोगः, तदुत्तरं चक्षुरिन्द्रिय मनस्संयोगः, तदुत्तरं चक्षुरिन्द्रिय घट संयोगः, तदुत्तरमेव घट प्रत्यक्षम् इति तत्र काचित् प्रक्रिया। अत एव पश्यन्तु इंद्रिय मनस्संयोगः इति अत्यन्तं मुख्यमस्ति। तत्र इंद्रिय मनस्संयोगः यदि नास्ति तर्हि अस्माकं प्रत्यक्षं न भवति। इदं स्फुटं पाठेषु, इदानीं क्लास् रूम् मध्ये इदम् अत्यन्तं स्फुटमस्ति। अध्यापकः किञ्चित् वदति, तत्र शब्दः आगच्छति, विद्यार्थिनः तत्र भवन्ति, पृष्ठे सति भो मया किमुक्तम् इत्युक्तौ सः नैव वक्तुं शक्नोति। किमर्थं? तस्य मनः तत्र नास्ति। इन्द्रियमस्ति, श्रोत्रेन्द्रियमस्ति, आचार्येण उच्यते, पुस्तकतः शब्दः तत्र गच्छति खलु, तर्हि गच्छति चेत् तत्र श्रावणप्रत्यक्षं भवेत्, तेन शाब्दबोधो भवेत्, किन्तु तस्य न भवति। किमर्थं? सः अन्यस्यैव विषये, अन्यस्मिन् विषये सः भ्रान्तः, परिभ्रान्तः अस्ति। अतः किमुच्यते? बॉडी प्रेजेंट माइंड एब्सेंट इत्युच्यते खलु। माइंड एब्सेंट इत्यस्य कः आशयः? इन्द्रिय मनसोः संयोगः नास्ति इत्यर्थः। उपनिषदि अपि इदम् अस्ति, अन्यत्र मना भुवं नाश्रौषमिति उच्यते। अन्यत्र मना भुवं नाम अन्यस्मिन् विषये मम मनः संलग्नम् आसीत्, अतः नाश्रौषं भवद्भिर्यदुक्तं तन्मया न श्रुतम्, अतः भवता यदुक्तं मया तत् नैव अवगतम् इत्युच्यते। तर्हि तत्र कः आशयः? किं नास्ति? पुस्तकतया विषय इन्द्रिय संयोगः अस्ति। तर्हि विषय इन्द्रिय संयोगः अस्ति चेत् तत् प्रत्यक्षं भवेत् खलु। प्रत्यक्षं परं न भवति। किमर्थम्? इन्द्रिय मनस्संयोगाभावात्। अतः इन्द्रिय मनस्संयोगः ज्ञानं नाम प्रत्यक्ष ज्ञानजनने व्यापारः इत्युच्यते। तथा च इन्द्रिय मनस्संयोगः केन जायते? इन्द्रियेण जायते। अतः इन्द्रियजन्यत्वम् इन्द्रिय मनस्संयोगे अस्ति। एवमेव इन्द्रियजन्य प्रत्यक्ष जनकत्वमपि इन्द्रिय मनस्संयोगे अस्ति। अतः इन्द्रिय मनस्संयोगं विना ज्ञानं नोत्पद्यते, प्रत्यक्ष ज्ञानं। अतः तज्जन्यत्वे सति तज्जन्य जनकत्व रूप व्यापारत्वम् इन्द्रिय मनस्संयोगे अस्ति। तादृश व्यापारवत्वं नाम व्यापार विशिष्टत्वं वैशिष्ट्यञ्च इन्द्रिये अस्ति इत्यतः इन्द्रियं किं भवति? व्यापारवत्वे सति असाधारण कारणं भवति इत्यतः प्रत्यक्ष ज्ञान कारणम् इन्द्रियम् इति वक्तुं शक्यते। अवगतं वा? विषयः अवगतः वा? आद्य सन्निकर्षातिरिक्त चतुर्विध सन्निकर्षाणाम्, आद्य सन्निकर्षातिरिक्त नाम किम्? आद्यः सन्निकर्षः नाम संयोगः तद् अतिरिक्त चतुर्विध सन्निकर्षाणां समवाय रूपत्वेन, चतुर्विध सन्निकर्षः नाम संयुक्त समवायः, संयुक्त समवेत समवायः, समवायः समवेत समवायः इति। एतेषां चतुर्विध सन्निकर्षाणामपि समवाय रूपत्वं नाम समवायान्तत्वम् अस्ति खलु। अतः अन्त्यतो गत्वा समवायेन परिसमाप्यते इत्यतः समवाय रूपः सः सन्निकर्षः इत्युच्यते। समवाय रूपत्वेन व्यापारत्वं न संभवति। व्यापारत्वं नाम जन्यत्व घटितं व्यापारत्वं तत्र न संभवति। किमर्थं? समवायस्य नित्यत्वात् न संभवति इति इन्द्रिय मनस्संयोगस्यैव बाह्य प्रत्यक्षे जननीये इंद्रिय व्यापारता बोध्या। तत्र इंद्रिय मनस्संयोगः एव बाह्य प्रत्यक्ष नाम बहिरिन्द्रियजन्य प्रत्यक्षे व्यापारः व्यापारता बोध्या। तदेव च मानस प्रत्यक्षे तु आत्ममनस्संयोगस्यैव सा बोध्या, सा नाम व्यापारता। नाम तर्हि आंतर प्रत्यक्षं नाम मानस प्रत्यक्षं, मानस प्रत्यक्षे तु आत्ममनस्संयोगः अस्ति। अतः आत्म मनः नाम इन्द्रियं नाम तत्र मनः एव खलु। अतः इन्द्रिय मनस्संयोगो नाम तत्र आत्ममनस्संयोगः इत्येव वक्तुं शक्यते। अतः तदेव तत्र व्यापारः भवति, तद् विशिष्टञ्च मनः भवति इति तत्र उपपादयितुं शक्यते इत्युच्यते। प्रत्यक्ष प्रमाण लक्षण मुक्त्वा प्रत्यक्ष प्रमाण किं प्रत्यक्ष प्रमाण लक्षण मुक्त्वा इंद्रियार्थ प्रत्यक्ष प्रमाण लक्षणम् आहा। इदं किं विचित्रमस्ति वा? कथमस्ति तत्र भवतां पुस्तके पाठः? मम पुस्तके उक्त्वा इति नैव श्रूयते किञ्चित्। प्रत्यक्ष प्रमाण लक्षणम् उक्त्वा प्रत्यक्ष प्रमायाः लक्षणम् आह इति अस्ति। प्रमायाः लक्षणम् इत्यपि सम्यक्, प्रमाण लक्षणम् इत्युच्यते चेदपि सम्यगेव। प्रत्यक्ष प्रमाण लक्षणम् उक्त्वा प्रत्यक्ष प्रमाण लक्षणमाह इत्यस्ति मम पाठे। तत्र तर्हि प्रमाण शब्दः उभयत्रापि प्रयुज्यते। कुत्र?
प्रमायां प्रमाणे प्रमाकरणे कथं प्रमीयते इति प्रमाणम् इति भावव्युत्पत्त्या प्रमाणशब्दः प्रमायां प्रयुक्तः करणव्युत्पत्त्या नाम प्रमीयते अनेनेति प्रमाणम् इति करणव्युत्पत्त्या प्रमाणशब्दः प्रमाकरणे अपि प्रयोक्तुं शक्यते। अतः प्रत्यक्ष प्रमाणलक्षणम् उक्त्वा नाम प्रमाकरणलक्षणम् उक्त्वा प्रत्यक्ष प्रमाणलक्षणम् उच्यते प्रमालक्षणम् उच्यते इत्यर्थः अपि सिद्ध्यति। तदनन्तरम् इदानीं करणं नाम किम् इति जातम्। अतः इन्द्रियं प्रत्यक्ष प्रमाणम् इति ज्ञातम्। इदानीम् अनन्तरम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इन्द्रिय अर्थ सन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इत्युच्यते। इंद्रियार्थ सन्निकर्षेति इदं लक्षणं जन्य प्रत्यक्षस्यैव लक्ष्यत्वाभिप्रायेण भवतु किमपि नास्ति। इन्द्रिय अर्थ सन्निकर्ष जन्यं ज्ञानम् इन्द्रियार्थयोः सन्निकर्षेण संबन्धवशात् यत् ज्ञानं जायते तद् ज्ञानं प्रत्यक्षं तद् ज्ञानं प्रत्यक्षज्ञानम् इत्युच्यते। अत्रापि सन्निकर्षजन्यम् इत्युक्तमित्यतः प्रत्यक्षं वस्तुगत्या द्विविधम् ईश्वर प्रत्यक्षम् अस्मत् प्रत्यक्षम् इति वक्तुं शक्यते। नाम ईश्वर प्रत्यक्षं तु नित्यं भवति अतः तत् जन्यं न भवति तदेव उच्यते। अतएव ईश्वर इदं लक्षणं जन्य प्रत्यक्षस्यैव जन्य प्रत्यक्षस्य नाम उत्पद्यमानस्य प्रत्यक्षस्यैव अभिप्रेतं लक्ष्यत्वाभिप्रायेण जन्यमेव प्रत्यक्षं लक्ष्यम् इत्यभिप्रेत्य इदं लक्षणम् उक्तम्। यदि ईश्वर प्रत्यक्ष नाम प्रत्यक्षम् ईश्वरस्यापि भवति अस्माकं यथा प्रत्यक्षं भवति ईश्वरस्यापि भवति किन्तु ईश्वर प्रत्यक्षं नित्यम् अस्ति। प्रकृते तु इन्द्रियार्थ सन्निकर्ष जन्यम् इत्युक्तम्। इदं जन्यत्वम् ईश्वर प्रत्यक्षे नास्ति। तर्हि तत् ईश्वरीय प्रत्यक्ष साधारणमपि नाम ईश्वर प्रत्यक्षं जीव प्रत्यक्षम् उभयविधमपि प्रत्यक्षं यदि लक्ष्यम् इत्यभिप्रेतं तर्हि तत्र लक्षणं किं स्यात् इति चेदुच्यते। ईश्वर प्रत्यक्ष साधारणं लक्षणं तु ज्ञानाकरणकं ज्ञानमिति। ज्ञान अकरणकं ज्ञानं ज्ञानं कारणं यस्य तत् ज्ञानकारणकं यत् ज्ञानकारणकं न भवति तत् ज्ञान अकारणकं ज्ञानमेव कारणं यस्त्र ज्ञाने न भवति। वस्तुतः अज्ञानकरणकम् इति भवेत् इति आशयः भवति किन्तु प्रकृते एवमेव स्वीक्रियते। ज्ञानम् एव ज्ञानं यस्मिन् ज्ञाने नाम यस्य ज्ञानस्य उत्पत्तौ ज्ञानं कारणं न भवति तत् ज्ञान अकारणकं ज्ञानम्। यस्मिन् ज्ञानस्य यस्य ज्ञानस्योत्पत्तौ ज्ञानं कारणं न भवति। इदानीं पश्यामः अनुमितिरस्ति अनुमितिं प्रति किं कारणम् अनुमानम् इत्युच्यते। अनुमानं नाम किं परामर्शः इत्युच्यते। परामर्शः नाम तत् किं ज्ञानमेव। वह्निं व्याप्य धूमवानयं पर्वतः इति ज्ञानं परामर्शः इत्यग्रे आगमिष्यति। तर्हि ज्ञानम् उपमितिकरणम् उपमानम् उपमानं नाम किं सादृश्य ज्ञानम्। अतः तत्रापि ज्ञानमेव करणम्। शाब्दबोधस्य करणं किं शब्दज्ञानं करणम्। अतः शब्दज्ञानेन शाब्दबोधो जायते। अतः अनुमितिः उपमितिः शाब्दबोधः इति त्रयमपि अथवा त्रिविधापि प्रमा ज्ञानकरणिका ज्ञानमेव करणं तत्र तासां। किन्तु प्रत्यक्षं किं भवति ततः भिन्नं। किमत्र करणम् इन्द्रियं प्रत्यक्षम् अत्र इन्द्रियम् अत्र करणम्। इन्द्रियं ज्ञानरूपं नास्ति तत् द्रव्यमेव। इन्द्रियं द्रव्यं तस्य ज्ञानमत्र नापेक्षते। इन्द्रियं स्वरूपसत् तत्र प्रत्यक्षं जनयति। अतः तत्र इन्द्रियमेव तत्र करणम् इत्युच्यते। इन्द्रियं तत्र करणम् इत्युच्यते। अतः ज्ञान अकरणकं ज्ञानं प्रत्यक्षम्। इदानीं ज्ञान अकरणकत्वम् इदम् ईश्वर प्रत्यक्षेऽपि अस्ति। ईश्वरः अपि जीवसदृशः एव नैयायिकमते। नाम अस्माकं यथा इन्द्रियाणि भवन्ति ईश्वरस्यापि इन्द्रियाणि भवन्ति। अस्माकं यथा ज्ञानं किन्तु तस्य ज्ञानं तु नित्यमस्ति अस्माकं ज्ञानं तु उत्पद्यते इत्ययं विशेषः अस्ति तावदेव। வெங்கடேஸ்வரன் புரியுதோ சொல்றது? புரியுது. भवतु ज्ञानं नाम व्याप्तिज्ञानं सादृश्यज्ञानं पदज्ञानं च तदेव करणं येषां तानि ज्ञानकरणकानि अनुमिति उपमिति शाब्दानि तद्भिन्नमित्यर्थः तदेव अत्र उपपादितम्। प्रत्यक्षे इन्द्रियाणामेव करणत्वं न ज्ञानस्य तथा च ज्ञान अकरणक ज्ञानत्वस्य
प्रत्यक्षसामान्ये एव विद्यमानत्वात् लक्षणसङ्गतिः इति। तर्हि एतावत्पर्यन्तं भवतु। अनन्तरं श्वः पठामः।